CIET NCERT द्वारा प्रस्तुतम् अस्ति। षष्ठी कक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। नवमः पाठः, पृष्ठसङ्ख्या 100। यो जानाति सः पण्डितः। संस्कृतसाहित्ये प्रहेलिकानां विशिष्टं स्थानमस्ति। प्रहेलिकाः आबालवृद्धं मानसिकम् उल्लासं जनयन्ति, बुद्धेः तार्किकशक्तिं वर्धयन्ति, चिन्तनक्षमतां विकासयन्ति, पूर्वजानां कवीनां बुद्धिमत्तां कल्पनाशक्तिं च दर्शयन्ति। भोजनान्ते च किं पेयं, जयन्तः कस्य वै सुतः, कथं विष्णुपदं प्रोक्तं, तक्रं शक्रस्य दुर्लभम्। विवरणम्। भोजनस्य अन्ते किं पानीयं, रिक्तस्थानं। जयन्तः कस्य पुत्रः, रिक्तस्थानं। विष्णोः सान्निध्यं कथम् उक्तं, रिक्तस्थानं। रिक्तस्थानम् आत्मना पूरणीयम्। न तस्य आदिर् न तस्यान्तो, मध्ये यस्तस्य तिष्ठति, तवाप्यस्ति ममाप्यस्ति, यदि जानासि तद्वद। विवरणम्। तस्य आदिः न अस्ति, तस्य अन्तः अपि न अस्ति, तस्य मध्ये यः तिष्ठति तत् तव अपि अस्ति, ममपि अस्ति, यदि जानासि तत् वद। रिक्तस्थानं। संख्या 3। वृक्षस्य अग्रे फलं दृष्टं, फलाग्रे वृक्ष एव च, अकारादिं सकारान्तं यो जानाति स पण्डितः। विवरणम्। वृक्षस्य अग्रे फलं दृष्टं, फलस्य अग्रे वृक्षः एव च, अकारः यस्य आदिः तथैव सकारः यस्य अन्ते अस्ति, तत्पदं यः जानाति सः पण्डितः। रिक्तस्थानं। संख्या 4। किमिच्छति नरः काश्यां, भूपानां को रणे हितः, को वन्द्यः सर्ववेदानां, दीयतामेकमुत्तरम्। पृष्ठसङ्ख्या 100। किमिच्छति नरः काश्यां, भूपानां को रणे हितः, को वन्द्यः सर्वदेवानां, दीयतामेकमुत्तरम्। विवरणम्। मनुष्यः काश्यां किमिच्छति, रिक्तस्थानं। युद्धे महाराजानां कः हितः, रिक्तस्थानं। कः सर्वदेवानां वन्दनीयः, एकपदेन उत्तरं ददातु, रिक्तस्थानं। संख्या 5। कुलालस्य गृहे ह्यर्धं, तदर्धं हस्तिनापुरे, द्वयं मिलित्वा लङ्कायां, यो जानाति स पण्डितः। विवरणम्। कुम्भकारस्य गृहे एकम् अर्धं किम् अस्ति, रिक्तस्थानं। हस्तिनापुरे तस्य अपरम् अर्धं किम् अस्ति, रिक्तस्थानं। द्वयं मिलित्वा पूर्णरूपं लङ्कायां किम् अस्ति, उत्तरं यः जानाति सः पण्डितः। रिक्तस्थानं। रिक्तस्थानानि आत्मना पूरणीयानि। प्रहेलिकानाम् उत्तराणि। संख्या 1। तक्रम् अथवा शक्रस्य अथवा दुर्लभम्। संख्या 2। नयनम्। संख्या 3। अनानसः। संख्या 4। मृत्युञ्जयः। संख्या 5। कुम्भकर्णः। तालिका। वयं शब्दार्थान् जानीमः। शब्दः अर्थः हिन्दी इंग्लिश मातृभाषया अर्थं लिखन्तु। पेयं पातुं योग्यं, पीने के योग्य, फिट फॉर ड्रिंकिंग, रिक्तस्थानं। सुतः पुत्रः पुत्र सन, रिक्तस्थानं। तक्रं मथितं छाछ, बटरमिल्क, रिक्तस्थानं। आर्तैः पीड़ितैः, पीड़ित जनों के द्वारा, बाय सफरिंग पीपल, रिक्तस्थानं। अर्धम् अर्धभागः, आधा हाफ, रिक्तस्थानं। कुलालस्य कुम्भकारस्य, कुम्हारका ऑफ द पॉटर, रिक्तस्थानं। रणे युद्धे, युद्ध में, इन वॉर, रिक्तस्थानं। पृष्ठसङ्ख्या 200। अवधेयांशः। पठन्तु, अवगच्छन्तु, लिखन्तु च। श्रीरामस्य गुरुः वसिष्ठः, वसिष्ठस्य शिष्यः श्रीरामः। कर्णस्य गुरुः परशुरामः, परशुरामस्य शिष्यः
कर्णः। अर्जुनस्य गुरुः द्रोणः। द्रोणस्य शिष्यः अर्जुनः। चन्द्रगुप्तस्य गुरुः चाणक्यः। चाणक्यस्य शिष्यः चन्द्रगुप्तः। पद्मपादस्य गुरुः शङ्कराचार्यः। शङ्कराचार्यस्य शिष्यः पद्मपादः। विवेकानन्दस्य गुरुः रामकृष्णः। रामकृष्णस्य शिष्यः विवेकानन्दः। ग्रन्थः ग्रन्थकर्ता च। रामायणस्य रचयिता वाल्मीकिः। वाल्मीकेः काव्यं रामायणम्। महाभारतस्य रचयिता व्यासः। व्यासस्य काव्यं महाभारतम्। कर्णभारस्य रचयिता भासः। भासस्य नाटकं कर्णभारम्। रघुवंशस्य रचयिता कालिदासः। कालिदासस्य काव्यं रघुवंशम्। पञ्चतन्त्रस्य रचयिता विष्णुशर्मा। विष्णुशर्मणः कृतिः पञ्चतन्त्रम्। हितोपदेशस्य रचयिता नारायणपण्डितः। नारायणपण्डितस्य कृतिः हितोपदेशः। पतिपत्नीसम्बन्धः। अरुन्धत्याः पतिः वसिष्ठः। वसिष्ठस्य पत्नी अरुन्धती। सीतायाः पतिः श्रीरामः। श्रीरामस्य पत्नी सीता। उर्मिलायाः पतिः लक्ष्मणः। लक्ष्मणस्य पत्नी उर्मिला। कुन्त्याः पतिः पाण्डुराजः। पाण्डुराजस्य पत्नी कुन्ती। रुक्मिण्याः पतिः कृष्णः। कृष्णस्य पत्नी रुक्मिणी। सुभद्रायाः पतिः अर्जुनः। अर्जुनस्य पत्नी सुभद्रा। पृष्ठसङ्ख्या 300। वयम् अभ्यासं कुर्मः। प्रश्नसङ्ख्या 1। पाठस्य आधारेण निम्नलिखितानां प्रश्नानाम् एकपदेन उत्तरं लिखन्तु। क. भोजनान्ते पातुं योग्यं किम्? ख. सर्वदेवानां वन्दनीयः कः? ग. जयन्तः कस्य सुतः? घ. लङ्कायां मिलित्वा कस्य पूर्णरूपम् अस्ति? प्रश्नसङ्ख्या 2। पाठस्य आधारेण निम्नलिखितानां प्रश्नानां पूर्णवाक्येन उत्तरं लिखन्तु। क. विष्णुपदं कथं प्रोक्तम्? ख. कस्य आदिः अन्तः च न अस्ति? ग. नरः काश्यां किम् इच्छति? घ. कुलालस्य गृहे अर्धं किम् अस्ति? प्रश्नसङ्ख्या 3। अधोलिखितानि शब्दरूपाणि पठन्तु, अवगच्छन्तु, स्मरन्तु च। तालिका। लिङ्गं शब्दः। षष्ठीविभक्त्यन्तानि रूपाणि। अकारान्त पुल्लिङ्गं। छात्रः एकवचनं द्विवचनं बहुवचनं। छात्रस्य छात्रयोः छात्राणां। विद्यालयः विद्यालयस्य विद्यालययोः विद्यालयानां। सुतः सुतस्य सुतयोः सुतानां। रामः रामस्य रामयोः रामाणाम्। आकारान्त स्त्रीलिङ्गं। सीता एकवचनं द्विवचनं बहुवचनं। सीतायाः सीतयोः सीतानां। कथा कथायाः कथयोः कथानां। प्रिया प्रियायाः प्रिययोः प्रियाणां। पृष्ठसङ्ख्या 400। तालिका। इकारान्त स्त्रीलिङ्गं। नदी एकवचनं द्विवचनं बहुवचनं। नद्याः नद्योः नदीनां। देवी देव्याः देव्योः देवीनाम्। अकारान्त नपुंसकलिङ्गं। पुस्तकं पुस्तकस्य पुस्तकयोः पुस्तकानाम्। उद्यानम् उद्यानस्य उद्यानयोः उद्यानानां। फलं फलस्य फलयोः फलानां। भोजनं भोजनस्य भोजनयोः भोजनानां। सर्वनामपदानि। अहम् अस्मद् मम आवयोः अस्माकं। त्वं युष्मद् तव युवयोः युष्माकं। तत् पुल्लिङ्गं तस्य
तयोः तेषां। तत् स्त्रीलिङ्गं तस्याः तयोः तासां। तत् नपुंसकलिङ्गं तस्य तयोः तेषाम्। एतत् पुल्लिङ्गं एतस्य एतयोः एतेषाम्। एतत् स्त्रीलिङ्गं एतस्याः एतयोः एतासाम्। एतत् नपुंसकलिङ्गं एतस्य एतयोः एतेषाम्। प्रश्न संख्या 4। उदाहरणानुसारं वाक्यानि लिखन्तु। यथा विद्यालयः, छात्रः। उदाहरणं विद्यालयस्य छात्रः गच्छति। क द्विचक्रिका, चक्रं। रिक्तस्थानं भ्रमति। ख वृक्षः, फलं। रिक्तस्थानं खादति। ग छात्रा, नाम। रिक्तस्थानं पृच्छति। घ रामः, पुस्तकं। रिक्तस्थानं आनयति। ङ मन्दिरं, शिखरं। रिक्तस्थानं पश्यति। पृष्ठ संख्या 500। प्रश्न संख्या 5। तालिकायां प्रदत्तानां शब्दानां षष्ठीविभक्तेः रूपाणि रिक्तस्थाने लिखन्तु। तालिका। अस्मिन् पृष्ठे एका तालिका अस्ति। तालिकायाः 3 विभागाः सन्ति। प्रथमः विभागः पुल्लिङ्गं, द्वितीयः स्त्रीलिङ्गं, तृतीयः नपुंसकलिङ्गं। पुल्लिङ्गं यथा देवः, देवस्य। वृक्षः, रिक्तस्थानं। द्वारपालः, रिक्तस्थानं। स्यूतः, रिक्तस्थानं। अनुजः, रिक्तस्थानं। अग्रजः, रिक्तस्थानं। पितामहः, रिक्तस्थानं। मातुलः, रिक्तस्थानं। प्राचार्यः, रिक्तस्थानं। विद्यालयः, रिक्तस्थानं। पितृव्यः, रिक्तस्थानं। स्त्रीलिङ्गं रमा, रमायाः। छात्रा, रिक्तस्थानं। दोला, रिक्तस्थानं। उपासना, रिक्तस्थानं। पुस्तिका, रिक्तस्थानं। भातृजाया, रिक्तस्थानं। अग्रजा, रिक्तस्थानं। स्नुषा, रिक्तस्थानं। लेखनी, रिक्तस्थानं। पत्नी, रिक्तस्थानं। पुत्री, रिक्तस्थानं। नपुंसकलिङ्गं भवनं, भवनस्य। उद्यानं, रिक्तस्थानं। वनं, रिक्तस्थानं। सूत्रं, रिक्तस्थानं। पत्रं, रिक्तस्थानं। यन्त्रं, रिक्तस्थानं। वातायनं, रिक्तस्थानं। पुष्पं, रिक्तस्थानं। सङ्गणकं, रिक्तस्थानं। गृहं, रिक्तस्थानं। वार्तापत्रं, रिक्तस्थानं। प्रश्न संख्या 6। रिक्तस्थानानि आत्मना पूरणीयानि। प्रश्न संख्या 6। रिक्तस्थानेषु कुटुम्बस्य परिचयं लिखन्तु। यथा मम नाम दिनेशः। मम पितुः नाम सुरेशः। मम मातुः नाम, रिक्तस्थानं। मम अनुजायाः नाम, रिक्तस्थानं। मम पितामह्याः नाम, रिक्तस्थानं। मम पितृव्यायाः नाम, रिक्तस्थानं। मम अग्रजस्य नाम, रिक्तस्थानं। मम पितामहस्य नाम, रिक्तस्थानं। मम पितृव्ययस्य नाम, रिक्तस्थानं। रिपीट। एतत् मम कुटुम्बकम्। पृष्ठ संख्या 600। प्रश्न संख्या 7। अधः श्रीरामस्य कुटुम्बस्य रेखाचित्रम् अस्ति। चित्रं दृष्ट्वा उदाहरणानुसारं वाक्यानि रचयन्तु। यथा रामस्य पिता दशरथः। वामतः श्रीरामस्य चित्रमस्ति। दक्षिणतः सीतायाः चित्रमस्ति। मध्ये दशरथः, कौशल्या, जनकः, सुनयना, लक्ष्मणः, लवः एतेषां चित्राणि सन्ति। रामस्य पिता दशरथः। दशरथस्य स्नुषा सीता। दशरथस्य पुत्रः रामः। सीतायाः श्वशुरः दशरथः। दशरथस्य पुत्रः रामः। रामस्य माता कौशल्या।
कौशल्यायाः स्नुषा सीता, सीतायाः श्वश्रूः कौशल्या, कौशल्यायाः पुत्रः श्रीरामः, रामस्य श्वशुरः जनकः, जनकस्य पुत्री सीता, सीतायाः पिता जनकः, जनकस्य जामाता रामः, रामस्य पत्नी सीता, सीतायाः पतिः रामः, रामस्य श्वश्रूः सुनयना, सुनयनायाः पुत्री सीता, सीतायाः माता सुनयना, सुनयनायाः जामाता रामः, रामस्य अनुजः लक्ष्मणः, लक्ष्मणस्य भ्रातृजाया सीता, सीतायाः देवरः लक्ष्मणः, लक्ष्मणस्य अग्रजः रामः, रामस्य पुत्रः लवः, लवस्य माता सीता, सीतायाः पुत्रः लवः, लवस्य पिता रामः। प्रश्न संख्या 8। निम्नांकित पुस्तक सूची मध्ये कस्य उपरि किम् अस्ति इति लिखन्तु। यथा उदाहरणम् 1 लीलावत्याः उपरि पंचतन्त्रम् अस्ति। उदाहरण संख्या 2 भगवद्गीतायाः उपरि लीलावती अस्ति। तिस्रः तालिकाः अस्मिन् पृष्ठे सन्ति। प्रथमा तालिका क पंचतन्त्रं, ख लीलावती, ग भगवद्गीता, घ रामायणं। द्वितीया तालिका ङ हितोपदेशः, च योगशास्त्रं, छ रघुवंशं, ज मनुस्मृतिः। तृतीया तालिका झ अमरकोशः, य अष्टाध्यायी, ट महाभारतं, ठ अर्थशास्त्रम्। उदाहरणानुसारं वाक्यानि लिखन्तु। पृष्ठ संख्या 700 योग्यताविस्तरः। 1 प्रकृष्टा हेलिका प्रहेलिका। हेला इत्यस्य क्रीडा इत्यर्थः अस्ति। प्रहिलति अभिप्रायं सूचयति इति प्रहेलिका। विनोदकलासु प्रहेलिका अन्तर्गता भवति। संख्या 2 षष्ठी विभक्तेः परिचयं प्राप्नुवन्तु। यत्र सम्बन्धः भवति तत्र षष्ठी विभक्तिः भवति। यथा बालकस्य पुस्तकम्, अत्र पुस्तकस्य सम्बन्धः बालकेन सह अस्ति, अतः बालक इति शब्दे षष्ठी विभक्तिः अस्ति। संख्या 3 अधोलिखितं गीतं सस्वरं गायन्तु स्मरन्तु च। हस्तकुटुम्बकम्। द्वयोः हस्तयोः नमस्कार शैल्यां मेलनम् अस्ति। एषः स्नेहालुः तातः अङ्गुष्ठः। निकटे निवसति ननु माता तर्जनी। ज्येष्ठा पुत्री दीर्घतमा मध्यमा। तस्याः भगिनी मनोरमा अनामिका। कनिष्ठबाला अन्ते च कनिष्ठिका। हस्तकुटुम्बं मम पश्य। हस्तद्वयेन प्रणमामि। आशीर्वादं विन्दामि। संख्या 4 अधोलिखितान् श्लोकान् पठन्तु, अवगच्छन्तु, स्मरन्तु च। अलसस्य कुतो विद्या, अविद्यस्य कुतो धनम्, अधनस्य कुतो मित्रम्, अमित्रस्य कुतः सुखम्। हस्तस्य भूषणं दानं, सत्यं कंठस्य भूषणं, श्रोत्रस्य भूषणं शास्त्रं, भूषणैः किं प्रयोजनम्। पृष्ठ संख्या 800 परियोजना कार्यम्। प्रश्न संख्या 1 स्वपरिवारस्य मित्रपरिवारस्य च परिचयं प्रत्येकं 10 वाक्यैः लिखन्तु। प्रश्न संख्या 2 मातृभाषया एतादृशानां पञ्चानां प्रहेलिकानां सङ्ग्रहं कुर्वन्तु। प्रश्न संख्या 3 क्रीडा। एकदा सर्वे गोपनागोपनं क्रीडन्ति स्म। तस्मिन् दिवसे अजितस्य क्रमः आसीत्। अजितः 100 यावत् गणयित्वा सर्वान् अन्वेष्टुं प्रस्थितः। मोहितः द्वारस्य पृष्ठे एव प्राप्तः। अजितः प्रकोष्ठे अन्यान् सर्वान् अन्वेष्टुम् आरब्धवान्। बबली कपाटिकायाः पृष्ठे प्राप्ता।
उमापर्यङ्कस्य अधः प्राप्ता। तदनन्तरम् अजितः क्रीडाङ्गणं गच्छति। मीता पितामह्याः पृष्ठे लब्धा। अजितः नाजियां क्रीडाङ्गणे अन्विष्यति। अजितः नाजियां यवनिकायाः पृष्ठे अपि अन्विष्टवान्। अजितः नजियाम् अन्वेष्टुं बहिः गच्छति। सः वृक्षस्य अधः स्थित्वा पुनः विचारयति स्म। नाजिया उपरिष्टात् कूर्दित्वा तस्मिन् धप्पा इति अकरोत्। अजितः पुनः अङ्कान् गणयितुम् इच्छति। इयमेव क्रीडा अस्मिन् पृष्ठे चित्रमाध्यमेन उल्लिखिता। अत्र वृक्षस्य अधोभागे अजितः अस्ति। सः किञ्चित् विचारयति। एका बालिका तम् अन्वेष्टुम् इतस्ततः पश्यति। 9मः पाठः समाप्तः। शृण्वन्तः आसन् षष्ठीकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। वाचनस्वरः डॉक्टर चंचल कुमारी, ध्वन्याङ्कनं मंजू कुमारी, निर्माणसहयोगः कुसुमलता, निर्देशनम् एवं निर्माणं विमलेश चौधरी एवञ्च प्रस्तुतिः CIET NCERT नवदेहली भारतम्।